Now moving on, our next speaker is Vidwan Vachaspati Joshi Shastriji, and he'll be speaking, delivering a Sanskrita talk on Khandakadya Granthe Vitanda Sancharaha. Just a brief introduction. Vidwan Vachaspati Shastriji is a traditionally trained Samskrita scholar from Dharwad, Karnataka, with deep roots in Gurukula tradition. Born into a family of renowned scholars, he studied under his grandfather and father before continuing advanced Shastra studies under eminent teachers across India. He has cleared formal exams such as Nyaya Abhigya, Nyaya Kovida, and Nyaya Chudamani, and completed his MA as Nyayacharya from RS Vidyapeetham, Tirupati. He also holds a PhD from Karnataka University. He currently works as Adhyapaka at Jagadguru Shankaracharya Samskrita Pathshala in Dharwad. A very warm welcome to you, Acharya. Thank you for making time for the session. Please go ahead and start your session. Shwete? Yes. Yeah, go ahead. श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अद्य अनेकैः विद्वद्भिः सपरिकरः खण्डरखण्डकाद्यग्रन्थः चिन्तितः। तत्र ग्रन्थकर्तुः परिचयः, ग्रन्थस्य परिचयः, तत्रत्याः विषयाः कथं प्रवर्तन्ते इत्येतेषु विषयेषु निपुणतरम् आलोचितं सर्वैः। तेष्वेव विषयेषु मदीयोऽपि कश्चित् अन्यतमः विषयः अत्र वर्तते इदानीं विवक्षितः। खण्डनखण्डकाद्यग्रन्थे नाम्ना तु स्पष्टमेव इदं प्रतीयते यत् खण्डनं प्राधान्येन चिकीर्षितमिति। सर्वत्र शास्त्रे स्वमतं यदा व्यवस्थाप्यते तत्काले यथा अस्माकं स्वमत व्यवस्थापनं तत्र अत्यन्तं प्रधानं भवति, तथैव यत् प्रसक्तं परमतं तस्य दूषणमपि तावदेव प्राधान्यम् आवहति। न्यायभाष्ये गौतमाचार्यैः प्रणीतानि न्यायसूत्राणि तत्र वात्स्यायन भाष्ये आरम्भे एव त्रिविधा हि शास्त्रस्य गतिः उद्देशो लक्षणं परीक्षा च इति उक्तम्। तस्य आशयः प्रथमतः उद्देशः नाम्ना पदार्थसङ्कीर्तनं किं क्रियते इति केवलं कथ्यते। अनन्तरं लक्षणं नाम इतरव्यावर्तको धर्मः। यद्वस्तु लिलक्षयिषितं तस्य वस्तुनः यत् असाधारणं स्वरूपं स्ववृत्त्यसाधारणो धर्मः लक्षणम्। तादृश लक्षणं द्वितीय स्तरे चिन्त्यते। प्रथमतः उद्देशः, अनन्तरं लक्षणं। स्ववृत्त्यसाधारण धर्म पुरस्कारेण अन्येषां व्यावर्तनम् अयम् अन्यस्मात् भिन्नः। यः लक्ष्यः तद्वृत्त्यसाधारण धर्मरूपेण लक्षणेन अन्यापेक्षया अयं कथं भिन्नः इत्येव इदं लक्षणं ज्ञापयति। तत् कृत्वा अनन्तरं वर्तते परीक्षा। परीक्षायां स्वमतं
यदा स्थाप्यते तत् परमत निराकरण पूर्वकमेव स्वमतं व्यवस्थाप्यते। तस्मात् तत्र पूर्वं परमत निराकरणम् आवश्यकं। तस्मादेव परमत निराकरण पूर्वक स्वमतं व्यवस्थापनं परीक्षा इति परीक्षायाः स्वरूपं बहुभिः ग्रन्थकर्तृभिः प्रदर्शितं तत्र तत्र। इदानीं चिन्तनीयः अयं विषयः, यदा इदं प्राचीन सूत्रभाष्यादिकं प्रवृत्तं तत्र अस्य कथनस्य आवश्यकता का आसीत् इत्युक्ते सर्वस्यापि दर्शनस्य कश्चित् सिद्धान्तः अभिमतो भवति। तस्मिन् सिद्धान्ते प्रतिपादनीये परैः ये दोषाः आपाद्यन्ते तेषां दोषाणाम् अपाकरणे कृते एव स्वमतं समीचीनतया निर्दुष्टतया व्यवस्थापितं भवति। अतः परमतनिराकरणमेव एव इति न, परमतनिराकरणपूर्वकमेव व्यवस्थापनं स्वमतस्य भवति सर्वत्र। अत्र परन्तु विशेषः खण्डनखण्डकाद्यग्रन्थे विषयस्तु मया उक्तः मदीयः वितण्डावादस्य तत्र सञ्चारः इति विषयः अस्ति। तस्य पूर्वं भूमिकारूपेण किञ्चित् इदानीं मया प्रागुच्यते। प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क निर्णय वादजल्प वितण्डा हेत्वाभास छल जाति निग्रह स्थानानां तत्त्वज्ञानान् निःश्रेयसाधिगमः इति सूत्रमस्ति। सूत्रे नैयायिकानाम् अभिमताः ये षोडश पदार्थाः ते अत्र प्रथमतः संगृहीताः प्रथमसूत्रेण। निःश्रेयसः नाम मोक्षः, न निःश्रेयसम् इति निःश्रेयसाधिगमः इति निःश्रेयसम् इत्यपि क्वचित् वैशेषिक तत्त्वज्ञान निःश्रेयसम् इत्यपि क्वचित् दृश्यते। परन्तु निःश्रेयसरूपमोक्षप्राप्तये पदार्थानां तत्त्वज्ञानम् आवश्यकं। तेषु पदार्थेषु वादजल्प वितण्डादीनामपि परिगणना कृता गौतममहर्षिणा। तेन अवगम्यते इदम् एतेषामपि स्वसिद्धान्तस्थापने अर्थात् तत्त्वज्ञानोपयोगिभूतं यत् शास्त्राध्ययनं तदङ्गत्वेन एतेषां स्वीकारः बहुभिः ग्रन्थकारैः क्रियते एव। तत्र तर्हि वादजल्पवितण्डा इति एतेषां त्रयाणां स्वीकारविषये भाष्यकारैः याः युक्तयः प्रदर्शिताः ताः उच्यन्ते इदानीं। कुतः इत्युक्ते अस्मिन् खण्डनग्रन्थे प्राधान्येन वितण्डावादः आश्रितः अस्ति। नैयायिकैः अङ्गीकृतानां लक्षणानां प्राधान्येन खण्डनम् अस्त्येव ग्रन्थेऽस्मिन्। अन्येषामपि तत्र आस्तिक नास्तिक दार्शनिक अभिमतानां सिद्धान्तानामपि निराकरणं प्रकरणे तत्र तत्र दृश्यते। परन्तु खण्डनरीतिः यदि सर्वांशे अवलोक्यते अस्मिन् ग्रन्थे सा प्राधान्येन वितण्डाम् आश्रित्य प्रवर्तते इत्येव स्पष्टं वयम् अवगच्छामः। तेन वादजल्पयोः स्वीकारः नेष्टः इति न, परन्तु वितण्डायाः तत्र तथा उपयोगः कृतः येन वस्तुतः वितण्डावादमाश्रित्य कथं परमतं दूषयितुं शक्यते इति श्रीहर्षेणैव तत्र लोकाय प्रदर्शितम्। गौतमाचार्यैः सूत्रं प्रणीतं तदुत्तरं न्यायशास्त्रप्रवर्तकैरपि उत्तरावर्तिभिः वाचस्पतिमिश्रादिभिः अपि एते विषयाः व्याख्याताः, तैश्च समधिगताश्च
तथापि वितण्डावादस्य माहात्म्यं कथं भवति परमतदूषणे इति सम्यक् प्रतिपादनं श्रीहर्षेणैव प्रथमतः प्रदर्शितम्। अत एव प्राक्काले तथा वितण्डावादस्य प्रचारः न दृश्यते तत्र ग्रन्थेषु। उत्तरोत्तरं ये ग्रन्थाः प्रवृत्ताः तेषु सर्वेष्वपि या रीतिरस्ति खण्डनरीतिः बहुतयः तथा सन्ति, तासां केवलं कण्ठमात्रेण कथनेपि पुरोवर्ती प्रतिवादी परास्तो भवति। तादृशं वैशिष्ट्यं श्रीहर्षेण अस्मिन् ग्रन्थे प्रदर्शितमस्ति। तत्र सूत्रे इदानीं परीक्षायाम् अंशद्वयमस्ति, स्वमतनिराकरणम् अनन्तरं परमतनिराकरणम् अनन्तरं स्वमतव्यवस्थापनम् इत्यंशद्वयम्। तथा च परमतनिराकरणं यदा क्रियते तत्काले तन्मतं दुष्टम् इति कथ्यते चेत् युक्तिभिः तावता पर्याप्तम्। स्वमतव्यवस्थापनं यदस्ति तद् वितण्डायां न भवति। वितण्डायां तत्र परीक्षा घटकीभूतः यः एकः अंशः तावानेव अंशः परिगृहीतः अस्ति। अत एव तत्र सूत्रमपि तथैव अस्ति। वितण्डा प्रतिपादकं गौतमीयं सूत्रं प्रथमे द्वितीये तृतीयं सूत्रं स प्रतिपक्षस्थापनाहीनो वितण्डा। स इति सः नाम जल्पः। तत्र वादः जल्पः वितण्डा इति क्रमः वर्तते। प्रथमसूत्रे वादस्य निरूपणं, द्वितीयसूत्रे जल्पस्य, तृतीयसूत्रे वितण्डायाः निरूपणमस्ति। तत्र किम् अस्ति? तत्त्वबुभुत्सोः कथा वादः। वादः यः वर्तते सः वादः तत्त्वं किम् इति यदा जिज्ञासितं तत्काले तदर्थम् अनुकूलः यः व्यापारः वादः अनुष्ठीयते सः कथा इति उच्यते। अनन्तरं विजिगीषु कथा जल्पः इति। तत्रैव उभयसाधनवती इति अपि एकः अंशः अस्ति। उभयसाधनवती नाम अतएव उक्तम् एकः परमतनिराकरणरूपः एकः अंशः एवं स्वपक्षस्थापनरूपः अंशः। एवञ्च तत्र द्वितीयसूत्रे यत् जल्पनिरूपणं कृतं तत् तृतीयसूत्रे स इति वर्तते। सपक्षस्थापनाहीना नाम स इति स नाम तत्र जल्पः एव यदा प्रतिपक्षस्थापनाहीनो भवति तदा तस्यैव वितण्डात्वं, जल्पस्यैव वितण्डात्वम्। अत एव तत्र स्वमतव्यवस्थापनमपि जल्पे वर्तते इत्येक अयं विशेषः। वितण्डायां तन्न भवति, केवलं परमतनिराकरणमेव तत्र विवक्षितम् इति एवम् अस्ति स्वरूपम्। अत्र कश्चन विचारः कृतः अस्ति भाष्ये, न्यायभाष्ये एव। यतोहि अत्र तु विषयप्रवेशापेक्षया वितण्डादीनां स्वरूपं किं तस्य च सञ्चारस्य एकमेव उदाहरणम् अहं ग्रन्थे विद्यमानम् एकं प्रकरणं स्वीकृत्य वक्ष्यामि। तस्मात् तत्र प्रथमतः भूमिकारूपेण अस्य आवश्यकता मया प्रदर्श्यते। तत्र वादजल्पयोः आवश्यकता अस्ति सप्रयोजनत्वात् इति गौतमैः प्रथमतः उक्तं, न एतैः वात्सायनभाष्यकारैः उक्तं। परन्तु वितण्डायाः अपेक्षा नास्ति, निष्प्रयोजनत्वात् इति एवं तैः विषयः आरब्धः। कुतः? तत्र तैः उक्तं यावत्पर्यन्तं तत्र वाचस्पतिमिश्रैः तात्पर्यटीकाकृद्भिः एवम् उक्तं वादजल्पकथयोर्हि न द्वयोः वादिप्रतिवादिनोः साधने समीचीने न संभवतः वस्तुनि विरुद्धधर्मद्वय समवाया भावा। तत्र वादः एवं जल्पः एतत् कुतः आवश्यकम् एतद्वयम् इत्युक्ते एकस्मिन्नेव वस्तुनि विरुद्धधर्मद्वयं न भवति।
यथा उदाहरणार्थं शब्दः नित्यः इति कैश्चित् उच्यते, शब्दः अनित्यः इति कैश्चित् उच्यते, उभयमपि शब्दे अङ्गीक्रियते इति तु न सम्भवति। यदि नित्यत्वं वा स्यात् अनित्यत्वं वा स्यात्, एकतर एव धर्मः तत्र अङ्गीकर्तव्यः। कथं भवति इत्युक्ते तदेव उक्तं, वस्तुनि विरुद्ध धर्मद्वय समन्वयाभावात्। तर्हि तेन किं कर्तव्यम् इत्युक्ते, एकस्य समीचीनः अन्यस्य, नाम एकस्य पक्षः युक्तः अन्यस्य पक्षः न युक्तः इति निर्णयः कर्तव्यः। तदुक्तं, तस्मात् द्वयोः एकस्य न्यायत्वं युक्तम्, एकस्य तु न्यायाभासः इति, एकस्य तु न्यायाभासत्वं युक्तम् इति वादजल्पाभ्यां विविच्यते इति समीचीनतया तैः उक्तम्। एवञ्च एकस्य पक्षस्य स्थापनार्थम् एतयोः प्रवृत्तिरस्तु, परन्तु वितण्डायाः निष्प्रयोजनत्वात् नैव स्वीकारः युक्तः इत्याक्षेपं कृत्वा तैः तदेव अनन्तरम् उक्तं, तत्र न्यायभाष्यमपि एवमस्ति, तत्त्वाध्यवसाय संरक्षणार्थं जल्पवितण्डे बीजप्ररोह संरक्षणार्थं कण्टक शाखावरणवत्, शाखा आवरणवत्, नाम तैः प्रथमतः एवम् आक्षेपं कृत्वा अनन्तरं समाधानम् उच्यते। तत्र जल्पः एवं वादश्च यथा अपेक्षितः तथैव वितण्डापि अपेक्षते। कुतः अपेक्षते इत्युक्तौ तदुक्तम्। एवञ्च तत्र वस्तुतः एतेषाम् इदं तत्र निरूपणं यदस्ति तत् सम्यक् अस्माभिः अवलोकनीयम्। वितण्डा इति यद् वर्तते खलु, तस्य आवश्यकता नास्ति इति यः वदति, तस्य कृते वयम् एवं वदामः, यथा एकं पुष्पं, समीचीनं पुष्पं, तस्य नाशः न भवति, न मा भवतु इति चेत् वयं तत्र किं कुर्मः, तस्य संरक्षणार्थं कञ्चन व्यापारम् अनुतिष्ठामः वयम्। स एव आशयः तत्र भाष्यकारैः प्रदर्शितः, वात्स्यायनैः। तत्त्वस्य अध्यवसायः यः वर्तते, नाम तत्त्वनिर्णयः, तस्य संरक्षणं यदि कर्तव्यं तर्हि बीजरूपेण जल्पः प्रवर्तते, अनन्तरं तत्र संरक्षणार्थं कण्टकशाखादीनां यथा तत्र उपयोगः अस्ति, तद्वत् जल्पवितण्डयोरपि उपयोगः अस्ति इति उक्तम्। एवञ्च परपक्षनिराकरणरूपं यत् प्रयोजनं तत् वितण्डायाः अस्त्येव। तस्मात् सप्रयोजनत्वात् वितण्डा अवश्यम् आश्रियते इति। इदं किमर्थमत्र उक्तं, कदाचित् एवं भवेत्, खण्डनखण्डकाद्यग्रन्थे श्रीहर्षेण या प्रक्रिया आश्रिता सा केवलं स्वमतमात्रसिद्धा, अद्वैतभिः एव सा प्रक्रिया आश्रिता, अन्येस्तु नाश्रिता। तस्मात् तया प्रक्रियया परमतं कथं दूषयितुं शक्यते इत्यपि शङ्का निरस्ता भवति। कुतः? इदं गौतमीयतन्त्रे, नाम परैः, न केवलं गौतमीयैः, सर्वैरपि आस्तिकनास्तिकदार्शनिकैः इयं प्रक्रिया आदृता अस्ति वितण्डा। तस्मात् तामेव प्रक्रियामाश्रित्य अनिर्वचनीयत्वं श्रीहर्षः असकृत् व्यवस्थापयति ग्रन्थे। पुनस्तदेव वितण्डा वितण्डा इत्यस्य इदानीं सम्यक् अस्ति। तत्र वितण्डा इति यदा अस्माभिः हस्ते तथैव स्थापयन्तु। एवं तथैव। अत्र वितण्डा इति शब्दार्थः कः इत्यपि द्रष्टव्यं। तर्हि वितण्ड्यते, व्याहन्यते नाम अनया किं प्रतिपक्षसाधनम् इति व्युत्पत्त्या परपक्ष उपघातः एव विवक्षितः। वितण्ड्यते नाम व्याहन्यते, खण्ड्यते, दूष्यते, किं परपक्षः
खण्ड्यते अथवा तानि प्रमाणानि न समीचीनानि इति वा एतदुभयं यत् तत्र दर्शितमस्ति इदम् एव वितण्डायाः प्रयोजनं भवति नाम परामते निराकरणमेव उभयं न परामते निराकरणमात्रम् अस्य प्रयोजनं तस्मात् अवश्यं वितण्डायाः आश्रयणं न केवलं स्वमतमात्रसिद्धं तेन किं भवति परामते निराकरणमपि नैयायिकमतमपि तथैव दूषितं नाम स्वारस्यं पश्यन्तु यैः नैयायिकैः विशेषरूपेण नाम तत्र वितण्डादीनां स्वरूपं यत् प्रदर्शितं तेव नैयायिकाः तैः आश्रितेन मार्गेण अथवा तैः आश्रितया प्रक्रियया तन्मतं श्रीहर्षेण खण्डितं तेन वैशिष्ट्यम् इदम् अवगतं भवति तेषां श्रीहर्षाचार्याणां सर्वदर्शनानाम् अपि विशिष्टः तत्र परिचयः आसीत् सर्वेष्वपि शास्त्रेषु तेषां गतिरासीत् अतः एव एतादृशं खण्डनं तैः कर्तुं शक्यम् आसीत् अन्यथा नैव शक्यते एतादृशं विशिष्टं कार्यं कर्तुं तस्मात् एतादृश जल्पस्य एतैः स्वीकारः कृतः तर्हि अत्र कुत्रापि स्वमतं व्यवस्थापनमेव नास्ति वा इत्यपि प्रश्नो भवति सम्पूर्णे ग्रन्थेपि परमतं विशिष्य निराक्रियते इति तु समीचीनं परन्तु स्वमतं यदि तैः प्रकटितं स्यात् तर्हि वितण्डायाः वितण्डात्वम् अपगच्छति खलु इत्युक्ते सत्यं स्वमतं विशिष्य न प्रदर्शितं तथापि अत्र अवश्यम् एतत् पङ्क्तिद्वयम् अहं पठामि खण्डनखण्डखाद्ये विद्यमानं तत्रैव श्रीहर्षाचार्यैः स्वमतं किम् इति तस्य प्रदर्शनं कृतमस्ति पङ्क्तिद्वयेन अन्यत्र कुत्रापि केवलं खण्डनमेव दृश्यते साक्षात् खण्डनमेव आरभ्यते तत्र स्वमतं कुत्रापि न प्रदर्श्यते परन्तु तत्र सम्यक् तैः पङ्क्तिः लिखिता तैः उक्तं मम च अनिर्वचनीयतयैव प्रतीतिव्यवहारव्यवस्था पर्यनियोग बाणवारणाय वज्रवारवाणायमाना विजयते भवद्भिः यत्किमपि निरूप्यते चेत् तस्य लक्षणं वक्तव्यं लक्षणं यदा उच्यते तदा लक्ष्यात् तद्भिन्नं भवति तर्हि लक्ष्यभिन्नेन केनचित् धर्मेण लक्षणभूतेन लक्ष्यम् अलक्ष्याद् व्यावर्त्यते इति वक्तव्यं तर्हि तत् यद् इदं लक्षणं यदि तदपि यदि सत् स्यात् तर्हि अद्वैतहानिः भविष्यति अद्वितीयं वस्तु सता द्वितीयेन वस्तुना कथं लक्षयितुं शक्यते ब्रह्म यद्वर्तते तदेव सत्यम् अन्यत् सर्वं मिथ्याभूतं तर्हि ब्रह्म लक्षणमपि यदि क्रियते तर्हि ब्रह्म भिन्नं तत् मिथ्याभूतं तत् कथं सत्यं लक्षयितुं प्रभवति तस्मात् तत् अस्माकं मते तु यः प्रश्नः भवति पर्यनियोगरूपः यः बाणप्रयोगः भवद्भिः क्रियते तस्य अनिर्वचनीयत्वरूपः यः अस्माकं वादः सः वारवाणः इति बाणस्य प्रतिरोधसाधनं यदा पुरोवर्ती बाणप्रक्षेपं करोति तेषां बाणानां तत्र यथा शरीरसंस्पर्शो न स्यात् तथा यत् शरीरस्य आच्छादकम् अस्त्रविशेषं वयम् उपयुञ्जामहे तादृशं वस्तु एव तत्र वारवाण इति शब्देन विवक्षितं तर्हि तादृशम् अस्माकम् आच्छादनमस्ति अस्माकं कोटे तत्र सुरक्षाकवचं तत् अनिर्वचनीयख्यातिः नाम अस्माकं तादृशी वर्तते
कीदृशोऽपि बाणः भवद्भिः परित्यज्यतां सः न अस्मान् बाधते इति। तर्हि तदुत्तरपङ्क्त्या किम् उक्तं? तदा इयं पङ्क्तिरस्ति ममत्वेदं दर्शनं। श्रीहर्षाचार्यैः अत्रैव केवलं स्फुटित नाम अत्र परमतखण्डनं क्रियते चेत् अस्माभिः अर्थतः अवगम्यते, यतैः भवद्भिः निर्वचनं कर्तुं न शक्यते किमपि इति उच्यते। तत्काले तस्य आशयः अयमेव तस्य अनिर्वचनीयत्वम् अस्ति। परन्तु इयं तु पङ्क्तिः स्पष्टतया तैः लिखिता, ममत्वेदं दर्शनं प्रतीतिसिद्धत्वात् अत्यन्तासिद्धिलक्षणं भवदपि जगत् तथा सत्वोपगमे बाध्यमानत्वात् अनिर्वचनीयमिति। अनया पङ्क्त्या तैः स्वमतं केवलं तत्र प्रदर्शितम्, अन्यत्र कुत्रापि एतैः वितण्डावादः न परित्यक्तः। अतः वितण्डारूपस्य अत्र वादस्य तथा तैः प्रचारः कृतः। तत्र अवश्यम् अतएव तदुत्तरवर्तिभिः एते विषयाः तथैव स्वमत साधनार्थम् एवमेव उपयुक्ताः अपि कैश्चित् उत्तरवर्तिभिः। तस्मात् तेषाम् अद्वितीयम् इदं यद् वैदुष्यं तद् अन्येषु विद्वत्सु इदं नैव द्रष्टुं शक्यते अस्माभिः। इदानीं किञ्चित् नाम 5 निमेषेषु केवलं वितण्डावादमाश्रित्य कथं परमतं दूषितम् इति एकं लघुप्रकरणं स्वीकृत्य अहं तत्र कथयामि, ततश्च विरमामि। लोके कश्चित् पृच्छति भवताम् इदं मतं मम मतम् इदम् इति व्यवहारः भवति। तत्काले भवद्भिः वितण्डा एव यदा प्रतिज्ञाता भवति, वितण्डया एव अहम् अत्र विवादं करोमि इति, तत्काले स्वमतं भवद्भिः नैव प्रकाशनीयं, तथा न कोऽपि दोषः, सः तस्य स्वरूपमेव तत्। तर्हि मम मतं किम् इति भवता न प्रष्टव्यं, भवन्मतं तन्न समीचीनं तावदेव। तदपि कथं न समीचीनं, भवदङ्गीकृतप्रमाणेनैव अहं तद् दूषयामि, न तु केवलं मम मात्रसिद्धं किमपि प्रमाणं तत्र मया प्रदर्श्यते। तत्र यथा नैयायिकैः एवं कश्चित् विषयः अङ्गीकृतः, नैयायिकैः नाम वैशेषिकदर्शने तैः इदं लक्षणमुक्तं, द्रव्यं नाम किम् इति पृष्ट्वा, द्रव्यं लोके यथा गुणवत्वेन प्रतीयमानं द्रव्यं भवति, क्रियावत्वेन प्रतीयमानं द्रव्यं भवति इति लोके अनुभवः अस्ति अस्माकम्। तत्र श्रीहर्षाचार्यैः सम्यक् वितण्डावादः कथं सञ्चारितः इति अहम् एतत् अंशे वितण्डावादस्य निरूपणं प्रदर्शयामि इदानीं। तत्र गुणाश्रयत्वं द्रव्यलक्षणं नाम अस्माभिः यदा परं प्रति बोधयितुं द्रव्यं नाम किम् इति यदा जिज्ञासितं भवति, तत्काले उच्यते यत्र गुणाः सन्ति, यत्र वा क्रिया वर्तते तद्द्रव्यम् इति वयं ब्रूमः। तर्हि तत्र तैः पृष्टम्, इतोपि गुणाश्रयः द्रव्यम् इत्यसङ्गतं। पश्यन्तु, साक्षात् तैः यद् भवद्भिरुक्तं तन्न समीचीनम् इत्येव आरब्धम्। तर्हि भवद्भिरुच्यतां द्रव्यलक्षणं किं? तन्न मम दायित्वं, मया तन्न वक्तव्यम्। मम मते कस्यापि निर्वचनं न सम्भवति इत्येव मया आरब्धमस्ति। भवद्भिः कथं प्रष्टुं वा शक्यते भवद्भिः किम् उच्यते इति? मम मतम् इति पृथक् किमपि नास्ति, भवद्भिः यत् निर्वचनं क्रियते तन्न समीचीनम् इत्येव मम आशयः। कथमेतत् लक्षणम् अवधारणीयम्? द्रव्यं गुणाश्रयः, गुणाश्रयत्वं द्रव्यलक्षणम् इति कथं वक्तुं शक्यते इत्युक्तौ प्रतीतिः प्रमाणम्। प्रतीत्या प्रतीतिर्भवति चेत् विषयस्थितिः, तर्हि कथं भवति? एको घटः, नीलस्फटः इति संख्या, रूपं, मधुरो गुणः, रसः, एते सर्वेपि यदाश्रये प्रतीयन्ते स एव आश्रयः द्रव्यशब्देन अभिधीयते। तर्हि यत्र गुणाः, तर्हि तत्र आचार्यैः एवं विकल्पितम्, अग्रे उक्तं संख्यारूपगुणवत्तया रूपादेरपि प्रतीतेः। तर्हि भवद्भिः
यत्र संख्या प्रतीयते तद् द्रव्यम् इत्युच्यते। गुणेऽपि संख्या प्रतीयते, नाम एकं रूपम् इति यदा वयं वदामः, रूपरूपगुणे एकत्वरूपगुणः संख्यारूपः गुणः प्रतीयते। तर्हि भवद्भिः द्रव्ये एव गुणाश्रयत्वम् इति यदुक्तं तन्न समीचीनम्। तर्हि नैयायिकः किं वदति? सः भ्रमः। वस्तुतः गुणाः द्रव्ये एव सन्ति, परन्तु गुणे यदि ते प्रतीयन्ते तर्हि समवायसम्बन्धेन गुणाः द्रव्यमात्रनिष्ठाः, ते यदि गुणे प्रतीयन्ते तर्हि भ्रान्तिः, भ्रमः वस्तुसाधको न भवति। परमात्मकप्रतीत्या एव विषयः साधयितुं शक्यते, अन्यथा न। तस्मात् भ्रान्तिः इति यदि नैयायिकः समाधानं वदति चेत् तत्र पृच्छ्यते पृथिव्यां कथम् अभ्रान्तिरिति वक्तव्यम् इति पृच्छन्ति। तर्हि पृथिवी पुष्पे गन्धः इति प्रतीतिः प्रमात्मिका, एवं रूपम् एकम् इति प्रतीतिस्तु भ्रमात्मिका। किं तत्र विपरीतमेव स्वीक्रियताम्? गुणेव गुणाः अङ्गीक्रियन्ताम्, द्रव्ये भासन्ताम् इति कुतः वैपरीत्यं कुतः न शङ्कितुं शक्यते? पुनः नैयायिकः किञ्चित् वदति, अस्माकं द्रव्यस्य गुणं प्रति कारणत्वमस्ति। द्रव्यमेव प्रथमतः उत्पद्यते, घटः, अनन्तरं रूपम् उत्पद्यते अथवा संख्या उत्पद्यते। तर्हि संख्यादिरूपगुणान् प्रति समवायिकारणं भवति द्रव्यम्। समवायिकारणीभूते द्रव्ये नियत पूर्ववृत्तित्वम् आवश्यकम्। कारणं पूर्वं भवति, कार्यं पश्चात् भवति। तस्मात् इयं युक्तिः मम मते अस्ति इति नैयायिकः यदि वदति तदुक्तम् आचार्यैः। गुणे गुणस्य गुणवत्तायां बाधकमस्माभिरवश्यं वक्तव्यं, निर्गुणा गुणाः इति सिद्धान्तादिति चेत् रूपादेः गुणवत्वस्यैव निश्चेतुम् अशक्यत्वात्। गुणवत्वस्यैव तत्र यदा भवद्भिः पूर्वमेव निश्चितं सः एव नियमः अस्माभिः दृश्यते। गुणे द्रव्ये गुणवत्वं भवति, अस्माभिः सः एव सिद्धान्तः अङ्गीकृतः। तस्मादेव तैः अग्रे उक्तं द्रव्यं यद्वर्तते बाधकम् अवश्यं वक्तव्यम् इति यदुक्तं। बाधकं किं? गुणे गुणवत्वे इदमेव बाधकं कारणत्व अनुपपत्तिः इति। तादृशकारणत्वानुपपत्तिः कदा? द्रव्यस्य गुणं प्रति कारणत्वं निश्चितं चेत्। परन्तु तदेव असिद्धम् इति अत्र विषयः बहु न निरूप्यते, यतोहि महान् विषयः अस्ति। तत्र मया केवलम् एतावदेव निदर्शयिषितं यत् यत्किमपि भवता क्रियते तत् न समीचीनम् इति दृश्यते इति इयं रीतिः अत्यन्तं विशिष्टतया खण्डनग्रन्थे दृश्यते सर्वत्र। एवं रीत्या प्राचीनैः यानि यानि रक्षणानि कृतानि द्रव्यस्य, गुणस्य, कर्मणः, सामान्यस्य एवं अभावस्य सर्वाणि लक्षणानि एवमेव दूषितानि। एवञ्च अन्ततः एतादृशलक्षणानां दूषणेन किं सिद्ध्यति इति पृष्टे सः पुनः तदेव वदति, अनिर्वचनीयत्वं। तदेव मया आरम्भे उक्तं, तत् अस्माकं वज्रलेपवद् वर्तते अनिर्वचनीयत्व सिद्धान्तः यः अस्माकं। यतोहि निर्वचनं क्रियते चेदेव बहवः अनर्थाः सम्भवन्ति, अनिर्वचनीयत्ववादे कोऽपि क्लेशो नास्ति इति एतावता विषयेण अहमत्र उपसंहरामि। श्रीहर्षाचार्याणां विषये जीवनवृत्तान्तविषये तु अत्यन्तं प्रसिद्धिः वर्तते। सरस्वत्याः विशेषानुग्रहं प्राप्ताः ते तत्र चिन्तामणिमन्त्रं उदयनाचार्याणां सिद्धान्तान् तथा प्रायते श्रीहर्षाचार्याः। तस्मात् तेषाम् इयं शैली अनितरसाधारणी, अद्वैत मतप्रतिष्ठापिका च। तस्मात् अस्माभिः तेषां शैली बहुत्र उपयुज्यतेपि तत्र खण्डनादिषु। तस्मात् एतेषां एतादृशग्रन्थः यः तैः दत्तः अस्मत्कृते,
तेन अनेके जिज्ञासा पिपासवः ये तत्र तादृश वितण्डावादमाश्रित्य कथं परमतं दूषयितुं शक्यते इति एतादृशी पिपासा येषाम् आसीत् ते अत्यन्तं तादृशीं पिपासां दूरीकृतवन्तः। अतः एतादृशः ग्रन्थः एतस्मिन् पर्याये तत्र अद्वैत अकादमी द्वारा इंडिका द्वारा विषयः स्वीकृतः अत्यन्तं युक्तः विषयः। अनेके विषयाः सन्ति चिन्तयितुम्। अतः एव सर्वैर्विद्वद्भिः तत्तन्मतं तैः विवक्षितः अंशः अत्र उक्तः। मयापि यथा कालं यथामति विवक्षितः अंशः अत्र प्रतिपादितः। एवं च एतादृश अवकाशं दत्तवद्भ्यः संस्थाजनेभ्यः हार्दान् धन्यवादान् समर्प्य अहं मदीयं वाक्यार्थम् उपन्यासम् उपसंहरामि। नमस्कारः। Dhanyavad Acharya for your lecture on the method of Vitanda. Thank you very much. Nagarajji, can you please do the English summary? Yeah, thank you, Vachaspati Joshi ji, for choosing such an interesting topic. Sriharsha himself, in the other texts of him and in Khandana Khandakadya itself, says that he created Khandana Khandakadya. In some text, he says Jalpa. He calls it Jalpa. He enjoyed Jalpa, and that is why he was doing. And many people take the method of Khandana Khandakadya as Vitanda, because he does not take the responsibility of presenting his own position. He spends all the time only in countering the other position. So it fits very well in Vitanda only. And how it is a Vitanda, and why he chose Vitanda as the method of his argumentation. All that was explained in detail by Vachaspati Joshi ji. He spent a large portion of his talk on uh, discussing the suitability of this method, and finally he took one example. The last part of his talk was spent on the example, but earlier the whole introduction was spent on the suitability of Vitanda, and he started with the necessity of doing the countering of the other person's position, why it becomes imperative, why it becomes important to counter the positions of the other Shastras. For Advaita Vedanta, particularly both Vedanta in general and Advaita Vedanta in particular. And then he goes on to analyze the Nyaya Shastra position, and in detail explains the commentaries of Gautama's sutras, and then shows that by the time of Gautama's sutras itself, there was this position of trying to explain the necessity of Jalpa and Vitanda also. There is an impression among the general people that Vada is the only right method of argumentation, and Jalpa and Vitanda are discarded. They are bad methods, it should not be taken up. But Vachaspati Joshi ji was showing that from within the Nyaya Shastra itself, Jalpa and Vitanda are not discarded methods. They are, the commentators are explaining the necessity for these two methods also, and how they are necessary, why that has to be taken up by a particular argumentation. After explaining all that, Vachaspati Joshi ji was saying, look at the beauty, Swarasyam Pashyantu. He was saying that the Sriharsha was using the same method that was elaborated and delineated in detail, showing all the techniques and methods of Vitanda that was established by Nyaya only. But using the same method, he was countering the same Shastra Nyaya.
So Nyaya explained the method of Vitanda, and he was using the same Vitanda to counter Nyaya. That is the beauty of this. What Sriharsha was doing is what Vachaspati Joshi ji was saying. And then, as an example, he was showing how to counter Nyaya. He was showing how the definition of Dravya, entity, individual entity itself in Nyaya has all the defects. And in that, he shows how Vachaspati Joshiji was showing how Sriharsha showed that if it is an entity having quality is an entity, entity is defined as something which has got a quality, and as one of the qualities you have number as the quality. If a numbered entity is an entity and this number is an inalienable property of the entity, then when did the property come? When did the quality, when did the property of that entity come? Did the entity come first, or its quality or property comes first? Obviously, the entity gets its all the qualities, and only by getting all the qualities that make the entity as an entity, it becomes an entity. So, why are you unnecessarily bringing which is already there in the entity? You know that the entity, the qualities of the entity, properties of the entity are the ones that are making the entity an entity. So then what is the use of saying that an entity is the one which has got property, which has got a quality? Your definition itself is a purposeless definition, which is stating the obvious. So stating the obvious is the defect in your definition. So by making such arguments, Sriharsha was showing how useless the definition of a Dravya entity in Nyaya is. And then Vachaspati Joshiji was saying that the other person, other side may say, okay, so my definition is wrong. What is your definition of Dravya? Then that is Vitanda. The nature of Vitanda itself is that, no, I have no position. I am only countering your position. You have a wrong position. To prove that is my uh, objective. So I am done with establishing the wrong in your definition. I have absolutely no definition, so I have no responsibility to prove. And by showing all such arguments, he was establishing, finally, he said, my purpose is only to show that the task that you have taken up, your objective of defining entities or anything in your subject matter itself is impossible task. It is undefinable. My purpose is to establish the undefinability, anirvachaniyata of everything. So I am done. Because I want to establish the anirvachaniyata, my purpose is done. Because by doing that, anyway, my position is that there is a definable entity called Brahman and Paramatman. So I have no other responsibility than just disproving your very task of defining things because they are undefinable is the position taken by Sri Harsha, is what Vachaspati Joshi ji wanted to conclude. धन्यवादः अत्यन्तं मदपेक्षया सम्यक् भवद्भिः विवरणं दत्तं Thank you. Namaste. धन्यवादः Thank you, Nagaraj, for the concise summary, and thank you again, Vidwan Vachaspati Joshi ji, for a very wonderful lecture on the topic of Vitandavada. Thank you very much.